तो इसमें हम देख रहे थे ना, ये जो अत्वसंतश्चा धातु में अंत ग्रहण पर प्रश्न उठाया, अतु असन, अतु अस, ये इतना ही कहते तो तदंत विधि तो हो जाती है, अतु अंत वाला संत वाला। लेकिन जहां अतु अंत में है वही लिया जाता है, तत्वतु जैसे है। अब अंत ग्रहण से ये बात होगी कि उपदेश में जो प्रयोग है एक देश के रूप में, उपदेश में जो प्रयोग है एक देशस्यापि अत्वन्तस्य परिग्रहार्थम, अन्यथा मतुपो ग्रहणम न स्यात्, अन्यथा मतुप का ग्रहण नहीं हो पाएगा। उपदेश रूप निर्ग्रह हेतु नायम अत्वंत, उपदेश में रूप के निश्चय करने के, रूप का निर्ग्रह करने, निश्चय का हेतु जो उपदेश है, हमारे क्या रूप है प्रत्यय का, इसका निश्चय करने का जो कारण उपदेश है ना, उस उपदेश में अत्यंत नहीं माना जा सकता। रूप निर्ग्रह हेतु उपदेश का विशेषण है। रूप निर्ग्रह का हेतु जो उपदेश है, लौकिको भी प्रयोगो क्रियते, उपदेशादि शब्द रूपम निश्चयते लौकिकात् वा प्रयोगात्, लौकिको ही प्रयोगो क्रियते उपदेशादि शब्द रूपम निश्चयते, मतुप चायम लौकिके प्रयोगे नात्वंता श्रूयते नापि उपदेश। मतुप जो है लौकिक प्रयोग में ना तो अत्वंत सुनाई पड़ रहा है ना उपदेश में है। मतलब दो चीजें होती हैं रूप का निश्चय करने वाले, एक तो लौकिक प्रयोग और एक उपदेश। लौकिक प्रयोग में तो हमको अतु सुनाई नहीं देता, तो शास्त्रीय प्रयोग ही पकड़ेंगे, और वहां ये अतु अंत वाला है नहीं। रूप के निश्चय के हेतु अपने पास दो साधन है, या तो लौकिक प्रयोग में वो अतुअंत में हो, या शास्त्रीय व्यवहार में वो अतुअंत में हो। शास्त्रीय व्यवहारे च अत्वन्ता नास्ति, लौकिके भी अत्वन्ता नास्ति, एवं तत्र महाभाष्ये पदे पदे आगच्छति। अत्वन्ततया नावधारयितुं शक्यते, अनवधारणार्थम अनवधार्यमाणत्वा न क्रियते। अंत ग्रहणे च सति अंत ग्रहण सामर्थ्यात् अत्वंत मात्र ग्रहणे, अत्वंत मात्र विज्ञायमाने उपदेशे प्रयोग एक देश भूत तस्यापि ग्रहणं भवति। अजन्मम शनि, अजंतानामंगानाम हनिगम्योश्च शनि परता जलादो परे दीर्घो भवति।
अजन्तानां विभीषति वि धातुरस्ति, तुष्टु सति स्तु धातुरस्ति, सर्पूर्वकया तु इति अवशिष्यते, चिकीर्षति चिकीर्षति इति रूपं कथं साधनीयं? चिकीर्षति क्री धातु अजन्मांसनि दीर्घ, पुनः दीर्घत्वे कृते रीति धातु किं किं जायते? चिकीर्षति। क्री धातुरस्ति सन प्रत्यय आ धातु का षेट बलादेशागम एकाग्रदेशन दाता निषेध सार धातु कार धातु कयो गुणा प्राप्नोति किंगति च निषेध पूर्वम गुण एटागम एकाग्रदेशन दाता पुनः गुण किंगति च इको झलति सनाकित्वत् इको झल सनाकित्वात् किंगति च इति निषेधः अजन्माम सनीति क्री दीर्घ रीति धातु इति त्वं पूर्ण रपरा रपर हलिच से हलिच इति दीर्घ सन्निगो इति प्रथम एकाचस्य दुर्वचनम् आदेश प्रत्ययो अत्र अकारः द्वितीयः अस्ति तस्य दुर्वचनं न भविष्यति कीर्ष कीर्ष इति भवति पूर्वव्यासः आदेशेषः ह्रस्व कुहोश्चु चिकीर्षिति जातम् चिकीर्षति इति रूपं सिद्ध्यति चिकीर्षति तर्हि अत्र जिहीर्षति ह्री धातु जिहीर्षति हन् धातु जिघांसति कथं भवति जिघांसति जिघांसति हन् सन अजनाम सनि अच स्थाने दीर्घो भवति दीर्घ श्रुत्या अच इति उपस्थितं भविष्यति ह्रस्वो भवति दीर्घो भवति प्लुतो भवति यत्र ब्रूयात् अच इति उपस्थितं द्रष्टव्यम् अन् धातु अच स्थाने दीर्घ हान् कन्यको आर् धातु कस्य वदाति एकाचुद्देश्यं दत्तात् इति प्रक्रिया सर्वत्र एषा प्रक्रिया अस्माभिः अवलोकनीया अस्ति तर्हि हान् से प्रथम एकाचस्य दुर्वचनम् पूर्वव्यासः अलादिशेषः ह्रस्व कुहोश्चु अभ्यासे चर्च संज्ञा किमस्ति जिघांसते जी अस्ति अग्रे हान् अग्रे पुनः किं जातं सप्तमे अध्याये तृतीये पादे सूत्रमस्ति हो हन्ते ऋणन्नेषु अभ्यासात् परस्य हो हन्ते ऋणन्नेषु अभ्यासाच्च हन्तेर् हकारस्य कवर्गादेशो भवति अभ्यासात् उत्तरस्य सप्तमे अध्याये तृतीये पादे पंचपंचाशतमं सूत्रमस्ति एवं किम् अवलोकयति तत्र उद्घाट्य पश्यतु अभ्यासात् पंचमी अभ्यासात् उत्तरस्य हन्तेर् हकारस्य कवर्गादेशो भवति जिहांसते किं जातमत्र जी हकारस्य गोकार तप जिघांसति हकारस्य हकारेण चतुर्थ जिघांसति पुनः सन धातो ने गम धातो अधिजिघांसते
गमेरिट परस्मैपदेषु परस्मैपदे तु गम धातु इटागमो भवति जिगमि सति भवति परम आत्मनेपदे तु इटागमो न भवति इति कृत्वा अधिपूर्वात् इङ् धातो गमि आदेशो भवति सन् प्रत्यये गम धातो गमेर इङादेशस्य इति वक्तव्यम् गम धातु यह इङादेशो भवति तस्य दीर्घो विधीयते यदि साक्षात् गम धातुरागच्छति तदा तस्य प्रत्युदाहरणम् अस्ति सन् जिगन् सते वत्सो मात्रा बछड़ा माँ से संगत होना चाहता है तर्हि अत्र अधिजिगांसते इङादेशस्य इङ् अध्ययने धातु अस्ति अधिपूर्वस्य प्रयोगो भवति तदा अधिजिगांसते गम धातु दीर्घत्वे कृते अभ्यास कार्ये कुहोश्चु इति गकारस्य जकार सन्निधायित्वम् अधिजिगांसते संजिगंसते वत्सो मात्रा स्वर्गम लोकम समजिगांसद् इति छन्दसि यद् अनिगादेशस्यापि दीर्घत्वं दृश्यते तदन्येषामपि दृश्यते इत्यनेन भवति अजि अजि सन समजिगांसद् इति छन्दसि यद् अनिगादेशस्यापि दीर्घत्वं दृश्यते तद् अन्येषामपि दृश्यते इत्यनेन भवति सुवर्गम लोकम अजिगांसन लौकिके प्रति किमस्ति अनिगादेशस्यापि गम धातु दीर्घत्वं यद् दृश्यते तथापि दृश्यते नारकः पुरुषः इति यस्माभिः ते प्रयोगः तथा विधा प्रयोगः दृष्टः नारकः पुरुषः अन्येषामपि दृश्यते षष्ठे अध्याये तृतीये पादे अन्तिमे सूत्रमस्ति अथवा इह अजग्रहणं न कर्तव्यं सनि दीर्घो भवति इति तावत् सूत्रं कर्तव्यं झन् हन् गमां तु कर्तव्यम् एव भविष्यति हन् धातोर् गम धातोस्तु ग्रहणं कर्तव्यम् एव भविष्यति अजग्रहणं न कर्तव्यम् इह अजग्रहणं न कर्तव्यं सनि दीर्घो भवति इति एतावदेव सूत्रं कर्तव्यं तत्र अचा गृह्यमाणस्य गृह्यमाणं किं भवति अत्र अचा अच के द्वारा गृह्यमाण माने अंगस्य विशेषणे सति सिद्धम अजन्तस्य दीर्घत्वम् तत्र कामचारो भवति गृह्यमाणम् अंगम अचा विशेषणीयम् अथवा अजन्तं गृह्यमाणेन विशेषणीयम् यथा गम धातुरस्ति हन् धातुरस्ति अत्र गृह्यमाणेन अचं विशेषयामः गृह्यमाणेन अचं विशेषयामः हन् धातु का गम काज गृह्यमाण के द्वारा इसको विशेषित करते हैं लेकिन अचा गृह्यमाणं यदा विशेषयामः तत्र गृह्यमाणम् अंगमिति भविष्यति अजन्तस्य अंगसेन विधिस्तदन्तस्य इति तदन्त विधिर्भवति तर्हि अत्र सनि दीर्घ इति सूत्रे क्रियमाणे अंगसिति वर्तते दीर्घसूत्र्यावाचस्य तो विशेषण विशेष्य भावं प्रतिकामचारात् हनिगम्योर दीर्घ विधानात् गृह्यमाणम् अंगम अचा विशेष्यते न तो अंगेन अचम् विशेषणेन तदन्त विधिर्भवति सिद्धमजन्तस्य दीर्घत्वं तथा यथा अकृत्सार्ध दीर्घाजन्तस्य दीर्घत्वं भवति तत्र अचा गृह्यमाणस्य विशेषणे अंगस्य विशेषणे सति
सिद्धम अजन्तस्य दीर्घत्वम तत्क्रियते प्रवृत्ति भेदेन गमेरपि विशेषणार्थम तत्क्रियते प्रवृत्ति भेदेन व्यापार भेदेन गमेरपि विशेषणार्थम अजन्तस्य अंगस्य दीर्घो भवति अजादेशस्य गमेरिति ततो न वक्तव्यमिदं गमेर इंगादेशस्य इति। व्यापार भेदेन तमेव दर्शयति। तत्क्रियते प्रवृत्ति भेदेन गमेरपि विशेषणार्थ अजन्तस्य अंगस्य दीर्घो भवति अजादेशस्य गमेरिति ततो न वक्तव्यमिदं गमेर इंगादेशस्य इति। एवं कथयन्ति गमेर इंगादेशस्य वार्तिकं न वक्तव्यम्। यदा वयम् एवं विचारयामः यत् अत्र अज्ग्रहणस्य आवश्यकता नासीत् पुनरपि अज्ग्रहणं कृतं तस्य तत् प्रयोजनं यत् प्रवृत्ति व्यापार भेदेन प्रवृत्ति भेदेन इति व्यापार भेदेन गमेरपि विशेषणार्थम् अजन्तस्य अंगस्य दीर्घो भवति अजादेशस्य गमे अर्थद्वयम् अज्ग्रहणं सामर्थ्यात् आवर्तते आवर्तते यथा तत्र अचुपसर्गात्ता इति सूत्रमस्ति तत् अच इति आवर्त्यते आवृत्यते आवर्त्यते किम् आवर्त्यते अज्ग्रहणम् आवर्त्यते अजन्तात् उपसर्गात् अच स्थाने अजन्तात् उपसर्गात् अजय स्थाने अच स्थाने तकारादेशो भवति। किम् उदाहरणं नित्यं परित्यम् इत्यादिकं भवति न यथा नि उपसर्गो अस्ति अग्रे दा अस्ति त अस्ति अजन्तात् उपसर्गात् परस्य आदि परस्य इति बाद में अर्थम अच स्थाने इति आवर्त्यते दकारः आकारस्य तकारादेशः खरिचैति खरिचैति तकारः षष्ठे अध्याये तृतीय पादे एकं सूत्रमस्ति दस्ति खरिचे दकारस्य तकारो भवति दकारस्य स्थाने यः तकारादेशः अत्र असिद्धत्वं प्राप्नोति अष्टमे अध्याये खरिचे इति तकारः जातः अत्र उपसर्गस्य ध्रिय मनुष्ये बहुलम् इकाकास्य किम् अस्ति दस्ति इकः इति अन्वर्तते दस्ति इगन्तस्य उपसर्गस्य दीर्घो भवति दा दा स्थाने यः तकारादि आदेशः तस्मिन् परतः इगन्तस्य उपसर्गस्य दीर्घो भवति दस्ति किमस्ति इकाकासे इति इकः अनुवर्तते इको है पीलो इकाकासे पिंडवहम उपसर्गस्य ध्येय मनुष्य बहुलम प्रकाश इगन्तस्य उपसर्गस्य का शब्दे दीर्घवति अनुकाश दस्ति दा इति तस्य यस्तकारादि आदेशः तस्मिन् परतः इगन्तस्य उपसर्गस्य दीर्घो भवति। तर्हि अहमेतत् कथयामि यथा तत्र अच इति आवर्त्यते तथैव अत्रापि अज्ग्रहणम् आवर्त्यते तथा किं भवति अजन्तस्य अङ्गस्य दीर्घो भवति अजादेशस्य च गमेर् दीर्घो भवति इति इंगादेशस्य गमेर् इंगादेशस्य इति न वक्तव्यं भविष्यति।
तत्क्रियते प्रवृत्तिभेदेन गमेरपि विशेषणार्थम अजंत संग से दीर्घ होती अजादेशस्य गमेरिति है गमेरिंगादेश तनोतेर विभाषा तनोतेरंगसनी जलादो विभाषा दीर्घ होती तितान सती तितन सती झलिते तितन सती शनिवंतर इत्यत्र तनोतेर उपसंख्याना इडागमो भवति विकल्पे शनिवंतर इत्यत्र तनोतेर उपसंख्याना इडागमो भवति विकल्पे शनिवंतर इत्यत्र तनोतेर उपसंख्याना इडागमो भवति विकल्पे तितान सती तितन सती विभाषा दीर्घ तितनी सती शनिवंतर इत्यत्र तनोतेर उपसंख्याना इडागमो भवति शनिवंतर बृहस्पतंबु श्रीश्वर्योर्न भर्जनाम इति सूत्रे तनोतेर उपसंख्याना तत्र एकं वार्तिकम् अस्ति तनिपति दरिद्राणां संख्याना तनिपति दरिद्राणां संख्याना तर्हि तितनि सति तितान् सति तितन् सति क्रमश्च कत्वे क्रम उपदाय विभाषा दीर्घो भवति कत्वा प्रत्यये झलादौ परतः क्रन्त्वा क्रान्त्वा क्रम उपदाय विभाषा दीर्घो भवति कत्वा प्रत्यये झलादौ क्रन्त्वा क्रान्त्वा विभाषा दीर्घो भवति क्रन्त्वा पुनः क्रान्त्वा झलिते क्रमित्वा प्रक्रम्य उपक्रम्य बहिरंगोपि ल्यपादेशः अंतरंगान विधीन बाधते इति पूर्व में दीर्घत्वं न प्रवर्तते झलिते क्रमित्वा झलादौ कत्वा प्रत्यय परता विभाषा दीर्घो भवति झलि किमर्थम् आनीयते अनुवृत्ति रूपेण तदा उच्यते क्रमित्वा अत्र इटाग्मे सति अत्र क्रमु धातु उदित अस्ति उदितो वा इति कत्वायाम् इड् विकल्पः उदितो वा कत्वा प्रत्यय इड् विकल्पो भवति तदा क्रमित्वा इति भवति अथ च क्रान्त्वा क्रन्त्वा प्रक्रम्य उपक्रम इति बहिरंगोपि लेवादेशः अंतरंगान विविधीन वादते इति पूर्वमेव दीर्घत्वं न प्रवर्तते पूर्वमेव अत्र अल्पविरामः न स्यात् पूर्वमेव दीर्घत्वं न प्रक्रम्य उपक्रमिति एवं पश्यन्तु प्रक्रम्य उपक्रम्य प्रक्रम धातु अस्ति अत्र कत्वा प्रत्यय तर्हि जलादौ कत्वा विकल्पेन दीर्घो भवति जलादौ कत्वा अस्ति विकल्पेन दीर्घो भवति अथ च द्वितीयं कार्यं प्राप्तं प्रयत्य समासे सति समासेन पूर्वे तो ल्यप आदेशः बहिरंगो अस्ति अथ कत्वा प्रत्ययं मत्वा क्रम इत्येतस्य दीर्घ अन्तरंगो अस्ति दीर्घत्वम् अन्तरंगं
ल्यबादेश बहिरंग अंतरंगान विविधीन बहिरंगो लबादते इति एका परिभाषा भवति। कुत्र ज्ञापिता अस्ति? अधोजग्भिर्लेप्तिकिति। तर्हि अत्र कृत्वा प्रत्ययस्य ल्यप् भविष्यति, पुनस्तु जलादि नास्ति इति कृत्वा प्रक्रम्य इति रूपं जायते। अवगतम्? प्रक्रम्य उपक्रम्य इति बहिरंगोपि ल्यबादेश अंतरंगान विविधीन् बाधते इति पूर्वमेवं गतं न प्रवर्तते। तो शूडन्नस्के च छैत्येतस्य तुकस्य तुक सहितस्य छकारस्य श आदेशो भवति, वकारस्य च ऊठ आदेशो भवति, अनुनासिकादौ प्रत्यय परतः क्वौ झलादौ च किंगति। क्वौ झलादौ च किंगति है। प्रश्न विष्णु अंतरंगत्वात् छेच इति तुकी कृते सतुकस्य सादेशः अंतरंगत्वात् छेच इति तुकी कृते तुक सहितस्य सादेशः अस्ति। तुक सहितस्य प्रश्न इति अस्ति न, प्रच्छ धातु। तुक सहितस्य छकार सकारादेशो तर्हि प्रश्न विष्णु इति जातः। वकारस्य च ऊठ शिव अग्रे स्योन। पश्यन्तु, शिव अग्रे अस्ति न प्रत्यय शोषुडन्नास्के अन्नासिकादौ प्रत्यय वकारस्य ऊठ इक्वलिटी प्राप्त उगन्त लघु से गुणापि प्राप्त पूर्वमपि प्राप्नोति गुण न प्रत्ययस्ति। क्यों न प्रत्ययो अस्ति न तु नास्ति, न प्रत्यय स्यात् न प्रमात् पूर्वमूठ क्रियते। उगन्त लघु दस्य गुणात् प्राप्नोति, वकारस्य च ऊठ प्राप्नोति। लघु गुणात् पूर्वम ऊठ क्रियते, तत्र कृते अंतरंगत्वात् अत्र अस्मिन् अस्यां परिस्थितौ अंतरंगत्वात् यणादेशः नानाश्रयत्वात् च न वार्णलङ्घनं बलियो भवति। इत्येतस्य यणादेशोऽपि प्राप्नोति, अथ उ इत्येतस्य सार्धातुकार धातुः ऊठा गुणादेशो भी प्राप्नोति। उकारस्योन तत्तु भवते उकारस्य गुणस्तु भवते। सी इत्येतस्य यणादेशः प्राप्नोति, तदा वकारस्य य ऊठ जाता तद् बहिरंग अस्ति। इकारस्य च यणादेशः अंतरंग अस्ति। अंतरंग कार्य करने में बहिरंग सिद्ध हो जाता है, तो यणादेश तो हो नहीं सकेगा। यणादेश कथं भवेत् यदि उकारः असिद्धत्वं प्राप्नुयात्। उकार यदि असिद्धो भवेत् तदा इकारस्य यण न भवितुमर्हति इति विचारः क्रियते। न प्रत्यय अस्ति उगन्त लघु गुणात् पूर्वमूठ क्रियते। अंतरंगत्वात् विवक्ष्यमाणो हेतु अंतरंगत्वात् वकारस्य ऊठ क्रियते पूर्वं नकारं मत्वा उगन्त लघुदस्यति अधिकम् अपेक्षते। वकारस्य ऊठ नकार मात्रम् अपेक्षते, तत्तु प्रत्ययम् अपेक्षे उगन्त लघुदस्यति गुणः भवति। तस्य क्षेत्रम् अधिकम् अस्ति, गुणस्य क्षेत्रम् अधिकम् अस्ति। वकारस्य ऊठ तु नकार मात्रम् अपेक्ष भवति इति अंतरंगत्वात् ऊठ पूर्वं प्रवर्तते। शिवेर कोणादिकेन प्रत्यय लघु गुणात् पूर्वमूठ क्रियते अंतरंगत्वात्।
तत्र कृते अंतरंगत्वात् यणादेशः नानाश्रयत्वात् च न वर्णदङ्गं बलियो भवति। वार्णकार्यात् अंगकार्यं बलवान् भवति। अत्र नानाश्रयता का अस्ति? नानाश्रयता का अस्ति? का अस्ति नानाश्रयता? न इति एतं मत्वा तु गुणः भवति। ऊठ् इत्येतं यणादेशः भवति, गुणः भवति। तर्हि गुण वर्णदङ्गं बलीय इति न वक्तुं शक्यते, यतोहि आश्रय भिन्ना भिन्ना भिन्नौ स्तः। आश्रयौ भिन्नौ स्तः न। किम् अस्ति अत्र? पश्यतु, आश्रय भिन्न कथम् अस्ति? यणादेशस्य आश्रय ऊठ् अस्ति, गुणस्य आश्रय न अस्ति। आश्रयभेदात् नानाश्रयत्वात् च न वर्णदङ्गं बलियो भवति इति परिभाषा अस्ति। एकत्रीकृत्य अंगवर्णयोरुत्पत्तिप्राप्ति एकम् एव निमित्तीकृत्य अंगवर्णयोरुत्पत्तिप्राप्ति वर्णदङ्गम्। अचोणिति वृद्धिरवकाशः गौरिति यणोवकाशः सकार इत्यत्र क्री अयति स्थिते उभय प्रसंगे परां वृत्तिं पादित्वा अंतरंगत्वात् यणि प्राप्ते वर्णदङ्गं बलीय इति वृद्धिर्भवति। क्री अयति स्थिते यथा वर्णदङ्गं बलीयो भवति इत्यस्य परिभाषाया समाननिमित्तत्वम् एवं अवलोक्यते। उभयमपि कार्यं यदा अन्यत्र सावकाशं भवति, कार्यद्वयं यदा अन्यत्र सावकाशं भवति, यथा एतेषां वितासां छेदः यथा यथा एवं कथयामि। अचोणिति इत्यस्य अवकाशः गौ। अचोणिति इत्यस्य अवकाशः गौ। गो प्रातिपदिकम् अस्ति। गोतो णित् निद्वद् भावे सति अचोणिति इति वृद्धिर्भवति। यणो अवकाशः दध्यत्र दधियत्र। चकार इत्यत्र क्री अ इति स्थिते इक्विवेलेंसी अपि प्राप्नोति, अचोणिति इति वृद्धिः अपि प्राप्नोति, वर्णदङ्गं बलियो भवति इति उच्यते। समाननिमित्तम् अस्ति अत्र। इक्विवेलेंसी अस्यापि निमित्तम् अयम् अ इति अज एव अस्ति, तथा च अचोणिति इत्यस्यापि निमित्तम् इतणित् प्रत्यये परे अस्ति न, तो कार इति वृद्धि भवति समाननिमित्तत्वात्। तो वर्णदङ्गं बलीय शिवेरोणादिकेन प्रत्यये लघु गुणात् पुनमुच् क्रियते तत्र अन्तरङ्गत्वात् यणादेशे नानाश्रयत्वात् च न वर्णदङ्गं बलीयो भवति। नानाश्रयत्वात् पुगन्तलस्य गुणो न भवति। तर्हि अत्र किं जातं पुनः? असिद्धं बहिरङ्गम् अन्तरङ्गे इति वक्तुं शक्यते। पुगन्तलौब्धस्य इति बहिरङ्ग गुण बहिरङ्गो अस्ति, यणादेशः अन्तरङ्गो अस्ति। तर्हि बहिरङ्गः असिद्धं बहिरङ्गम् अन्तरङ्गे कार्य कर्तव्ये, यणादेशे कार्य कर्तव्ये। बहिरङ्गः गुणः असिद्धो भवति। असिद्धे सति किं जायेत्? किम् अत्र भवेत्? गुणः असिद्धो भवति, तदा कथम् अत्र गुण? हाँ जी सम्यक्तया यापयन्तु। न दृश्यते जी नैव जी सम्यक्तया न दृश्यते। न दृश्यते किम्? सम्यक्तया न दृश्यते। ओम भगवान
हाँ, जी ठीक से दिखाई नहीं दे रही है, ब्लर ब्लर दिखाई दे रही है। लाल। प्रॉब्लम तो है जी। हैं? प्रॉब्लम तो अपने में है कुछ। वहां से वाइब्रेशन दिख रहा है। कथयन्ति स्योन इत्यत्र वकारस्य रोणादिके तत्र महाभाष्येऽपि अयं प्रसङ्गः उपस्थापितः। सूत्रमस्ति येन विधिस्तदन्तस्य। येन विधिस्तदन्तस्य योन अंतरंगत लक्षण अंतरंग लक्षण सेनादेश बहिरंग लक्षण गुणाभाग को प्रसिद्धेत ऊन शब्द आश्रित यणादेश एवं तत्र कथयन्ति सी शिव न तीत्यस्य ऊट अग्रे न ऊन शब्द आश्रित यणादेश न शब्द आश्रित गुण केवलं न शब्द आश्रित गुण होति सम्प्रति सम्यक् पश्यन्ति भवत्याः सम्यक् पश्यन्ति न वा भगिन्या जी थोड़ा तो दे रही हाँ? है। जी ठीक है। ऊन शब्द तो ऊन शब्द आश्रित यणो बहिरंगत्वं साध्यते गुणस्य अंतरंगत्वं प्रदर्श्यते न शब्द आश्रित गुण अस्ति पुगन्त लब्धस्य गुणो अस्ति तर्हि न शब्द आश्रित गुण अस्ति तर्हि गुण अंतरंग ऊन शब्द आश्रित ऊन शब्द आश्रित यणादेश बहिरंग इति महाभाष्ये लिखितमस्ति परिभाषायाम् अंग शब्दो निमित्त पर यण निमित्त ऊन शब्दावयवत्वे न शब्दस्य ततो बहिरंग बहिष्वभाव गुण गुण निमित्ता निमित्त न शब्दात् ऊन शब्दस्य बहिर्भूत उकार घटितत्वात् यणो बहिरंगत्वम् असिद्धं बहिरंगम् अंतरंगे
बहिरंग लक्षण गुणाबाधक से यणादेश से बहिरंग अंतरंग लक्षण से यणादेश बहिरंग लक्षण गुणबाधक से ऊन शब्द मासित यणादेश न शब्द मासित गुण अंतरंग लक्षण से यणादेश से ऊन शब्द मासित यणादेश तरी यणो बहिरंगत्वं गुणस्य अंतरंगत्वं अत्र तु सा वार्ता न आनीता अत्र तु एवं कथयन्ति यत् शिव इत्यत्र औणादिके न प्रत्यय लघुप्त गुणात् पूर्वम् उट् क्रियते तत् कृते अन्तरङ्गत्वात् यणादेशो नानाश्रयत्वात् च न वारणादङ्गं बलियो भवति च्योना इत्यत्र वारणादङ्गं बलियः कथं नास्ति यत् नानाश्रयः अस्ति पौच्छस्य शब्द प्राट की प्रत्यय परता क्विप वचि प्रत्यायतस्तु कटप्रुजी शीणाम दीर्घत्वम असंप्रसारणम च जू श्री वार्तिकम अस्ति क्विप वचि प्रत्यायतस्तु कटप्रुजु शीणाम दीर्घत्वम असंप्रसारणम च दीर्घस्य भवति क्विप च प्रत्ययो भवति शब्द प्राट छक छकारस्य शकारो जाता है पुनः भ्रस्त भ्रस्त इति सूत्रेण शकार से मूर्धन्य शकार जलान सन्ते डकार वावसने टकार शब्द प्राट इति कथं भवति शब्द प्रच्छ विप्रत्यय सर्वापारी लोप अग्रे दीर्घो भी भवति पुनः शकारस्य शकार भ्रस्य भ्रस्य पुनः अस्य वावसने द पुनः द शब्द प्राट संप्रति भी दृश्यते न वा दृश्यते भगिन्या न श्रूयते न च दृश्यते न च श्रूयते नेटवर्क की प्रॉब्लम हो रही है न शृणोमि अहं तु किं कथयन्ति जी अब थोड़ी थोड़ी दिखाई दे रही है नेटवर्क की प्रॉब्लम हो रही थी जला दो छस्य हाँ आगे है अक्षद्यु हिरण्यद्यु सिद्धमैरंगन्तरंगिनाजन्तरेति प्रतिसिध्यते असहमतः अंतरंगे यत्र अंतरंगे बहिरंगे वा अचोरानन्तर्यमाश्रियते तत्र बहिरंग परिभाषा न प्रवर्तते यत्र अंतरंगे बहिरंगे वा अचोरानन्तर्यमाश्रियते तत्र बहिरंग परिभाषा न प्रवर्तते हिरण्यद्यु अक्षद्यु अक्षद्यु अस्ति अक्षय दिव्यति अक्ष दिव विप सर्वापारिलो शोषुडन्नास्के च उपपद समास अस्ति अक्षय दिव्यति तर्हि अक्ष दी ऊट विप इत्यस्य लोपो जाता इको एण्सि तर्हि पश्यन्तु क्विप् प्रत्ययं बत्वा वकारस्य ऊट् क्रियते इकारस्य तु इको एण्सि यणादेशः तर्हि अंतरंग कार्य कर्तव्ये बहिरंगम असिद्धं भवति चेत् वकारः अत्र आगच्छति असिद्धत्वे वकारः दृश्यते पुनः इको एण्सि न भवितुमर्हति तदा
नाजानंतरी बहिष्टु प्रकृति अंतरंगे बहिरंगे व्याकारी क्रियमाणे अचोरानंतर्येण यद अंतरंगे बहिरंगे वा यदा कार्यम् अंतरंगं वा बहिरंगं वा किमपि कार्यं क्रियते अंतरंगे बहिरंगे वा अचोरानन्तर्यम् आश्रियते अंतरंगे बहिरंगे वा अचोरानन्तर्यम् आश्रियते तत्र बहिरंग परिभाषा न प्रवर्तते। अचोरानन्तर्यम् अस्ति न अत्र इ उ इत्येतयोः अनन्तर्यम् अस्ति नाजानन्तर्ये अचोरानन्तर्यं यदा इष्यते अंतरंगे वा बहिरंगे वा कार्यकर्तव्ये अचोरानन्तर्यम् इष्यते चेत् बहिरंग परिभाषा न प्रवर्तते। तत्तुकोर सिद्धा इत्यत्र ज्ञापिता अस्ति एषा परिभाषा सत्तुकोर सिद्धा अत्र एषा परिभाषा ज्ञापिता अस्ति। यत्र द्वयोरचोरानन्तर्यं तत्र एषा परिभाषा नाजानन्तर्यं वैष्णवं स्वयमर्थः अचोरानन्तर्ये सति बहिरंग परिभाषा न प्रकल्पते। अंतरंगे बहिरंगे वा अचोरानन्तर्यम् आश्रियते तत्र बहिरंग परिभाषा न प्रकल्पते। जलादौ छस्य पृष्ठा पृष्ठवान् पृष्ठवा इति कत्वा प्रत्यय वकारस्य द्युता द्युतवान् द्युत्वा किंगति इत्येव द्युभ्यां द्युभि किंगति इत्येव द्युभ्यां द्युभि इति भवति। ऊठी कृते दिवौतिति तपरत्वात् मात्रा कालो भविष्यति। दिवौतिति तपरत्वात् मात्रा कालो भविष्यति। केचिदत्र किंगति च इति नानुवर्तयन्ति। कथं द्युभ्यां द्युभि इति द्युभ्यां दिव अग्रे भ्याम अस्ति किं कथयन्ति अत्र द्युभ्यां दिव अग्रे भ्याम अस्ति। यदि किंगत् प्रत्यय नागच्छति चेत् अत्रापि वकारस्य ऊट् स्यात्। पुनः इक्वलेंसी द्युभ्याम् इति इष्यते शब्दरूपं द्युभ्याम् इति स्यात्। इष्टः प्रयोगः अस्ति अत्र द्युभ्याम्। एवं पृच्छन्ति यत्र कथमत्र द्युभ्यां यावता ऊठ भवति किंगति इति नानुवर्तयन्ति चेत् ऊठी कृते दिव तपरत्वात् मात्रा कालो भविष्यति। कथयन्ति ऊठी कृते सति पुनः दिवौत् इति ह्रस्वकारादेशो भविष्यति। तर्हि नास्ति आपत्तिः। छसां स इत्यच्छ ग्रहणं न कर्तव्यम् अनेन हि सर्वत्र षकारो विधीयते। यदि किंगति इति नानुवर्तयन्ति तदा छसां स इत्यत्र छ ग्रहणं न कर्तव्यं भवति। यतोहि अनेनैव हि सर्वत्र षकारो विधास्यते।
अनेन हि सर्वत्र शकारो छकारस्यापि शकारो विधीयते पुनः शकारस्य च मूर्धन्यादेशः व्रस्त भ्रस्तिज मृजिराजत छशांस तत्र सूत्रे छकार ग्रहणं न कर्तव्यम् अनेन सूत्रेण सर्वत्र शकारो तालव्य शकारो विधीयते पुनः तेन सूत्रेण सकारस्य मूर्धन्यादेशो भविष्यति व्रस्त भ्रस्त इति सूत्रेण छकारस्य पूर्वम अनेन सकार क्रियते पश्चात तेन सकारस्य मूर्धन्यादेशो भविष्यति छशांस इत्यच्छ ग्रहणं न कर्तव्यम् अनेन हि सर्वत्र शकारो विधीयते ऊठस्टित् करणात् टित् करणम् एतेदत्युर्सु इति विशेषणार्थम् ऊठस्टित् ठित् करणम् एतेदत्युर्सु इति सूत्रे विशेषणार्थम् वाहुट् इति अयमपि ठितैव ज्वर त्वर स्त्रीवि अवाम उपधायाश्च ज्वर त्वर स्त्रीवि अव मव इति तेषाम् अङ्गानां वकारस्य उपधायास्ते स्थाने ऊठ इत्यमादेशो भवति क्वौ कर्तानुनासिके झलादौ च किंगति ज्वर त्वर अङ्गानां वकारस्य उपधायाश्च स्थाने ऊठ इत्यमादेशो भवति यथा जु जुरौ जुर जुः जुरौ जुर जूर्ति तुः तुरौ तुर तुर्ति स्रुः अग्रे स्त्रीव धातुस्तु स्रु आदेशे वंग आदेशो भवति ह्रस्वकारो भवति स्रु अत्र तु ऊठ दीर्घ उकार पुनः वंग आदेशे स्रुवौ स्रुव श्रुतः श्रुतवान् श्रुति अवधातु उपधाया वकारस्य स्थाने ऊठ उः अग्रे औ प्रत्यय उवंग आदेश उवौ उवः ऊति मुः मुवौ मुवः मूति ज्वर त्वरोरुपधाया वकारात् परा ज्वर त्वर इत्यत्र वकारात् परा उपधा अस्ति स्त्रीवि अवि मव इत्यत्र उपधा पूर्व अस्ति स्त्रीवि धातु अव धातु मव धातु इत्यत्र उपधा वकारात् पूर्व अस्ति ज्वर त्वर इत्यादिषु उपधा वकारात् परा स्त्रीवि अव मव पूर्व अस्ति तर्हि जुः जुरौ जुर अनुनासिके जलादौ च किंगति ऊठादेशो भवति पुनः राल्लोपा रेफाद् उत्तरयोः छोर लोपो भवति क्वौ परता झलादौ किंगति च परता मूर्छा मुः मुरौ मुरः मूर्तः मूर्तवान् मूर्तिः न ध्याख्या प्री मूर्छि मदाम इति निष्ठानत्व भावः न ध्याख्या प्री मूर्छि मदाम निष्ठानत्व भावः ध्याख्या प्री मूर्छि मदाम इति निष्ठानत्व भावः निषेध अस्ति मूर्ता मूर्तमान इति रेफात् परस्य तकारस्य नकारादेशः ऊर्च्छा हु हुरौ हुर पूर्ण पूर्णवान् पूर्ति राल लोपे सतुकस्य छस्य भावात् केवलो गृह्यते रेफात् परस्य लोपे सति सतुकस्य छस्य भावात् तुक सहितस्य छस्य भावात् केवलो गृह्यते ऊर्च्छा इत्यत्र राल लोपे सतुकस्य भावात् केवलो गृह्यते वकारस्य तुर्वी तु तुरौ तुर तूर्णा तूर्णवान् तूर्ति धुर्वी धु धुरौ धुर धूर्णा धूर्णवान् धूर्ति ओम शांति शांति शांति।